10,000 बाल सूर्यों के समान तेज वाले, 5 मुख एवं 3 नेत्र वाले नीलकंठ महादेव का ध्यान सुनने को मिले तो स्वयं को परम भाग्यशाली समझना चाहिए। जिन्होंने अपने करकमल में त्रिशूल, मुदगर, तलवार और शक्ति को धारण कर रखा है और जिनके 4 मुख है, ऐसे सर्वसमर्थ दिव्य रूप एवं अस्त्रों को धारण करने वाले पशुपतिनाथ का ध्यान सुनने को मिले तो स्वयं को पुण्यात्मा समझना चाहिए। यह ध्यान मंत्र आसानी से किसी के जीवन में नहीं आते। शिव कृपा यहाँ तक लेकर आई है तो अवश्य सुने और भाग्य प्रबल करें। ऐसे गुप्त और रहस्यमयी स्तोत्र स्तुतियाँ हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में जय श्री नीलकंठ, जय श्री पशुपतिनाथ कमेंट करना न भूलें। आइए सुनते हैं नीलकंठ पशुपति ध्यानम। ओम अथ श्री नीलकंठ पशुपति ध्यानम। बालार्कायुत तेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलं नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलं त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुं दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्। बालार्कायुत तेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलं नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलं त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुं दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्। बालार्कायुत तेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलं नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलं त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुं दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्। बालार्कायुत तेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलं नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलम् त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुम् दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्। बालार्कायुततेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलम् नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलम् त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुम् दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्। बालार्कायुततेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलम् नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलम् त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुम् दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्। बालार्कायुततेजसं धृतजटा जूटेन्दुखण्डोज्ज्वलम् नागेन्द्रैः कृतभूषणं जपवटीं शूलं कपालं करैः खट्वाङ्गं दधतं त्रिनेत्रविलसत् पञ्चाननं सुन्दरम् व्याघ्रत्वक्परिधानमब्जनिलयं श्रीनीलकण्ठं भजे। मध्याह्नार्कसमप्रभं शशिधरं भीमाट्टहासोज्ज्वलम् त्र्यक्षं पन्नगभूषणं शिखिशिखाश्मश्रुस्फुरन्मूर्धजम् हस्ताब्जैस्त्रिशिखं समुद्गरमसिं शक्तिं दधानं विभुम् दंष्ट्रा भीमचतुर्मुखं पशुपतिं दिव्यास्त्ररूपं स्मरेत्।